ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಸ್ಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ಮೌಲೌ ಕಿನ್ನು ಮಹೇಶಮಾನಿನಿ ಜಲಂ ಕಿಂ ವಕ್ತ್ರಮಂಬೋರುಹಂ ಕಿಂ ನೀಲಾಲಕವೇಣಿಕಾ ಮಧುಕರೀ ಕಿಂ ಭ್ರೂಲತಾ ವೇಚಿಕಾ ಕಿಂ ನೇತ್ರೇ ಶಫರೌ ಕಿಮುಸ್ತನಯುಗಂ ಪ್ರೇಂಖದ್ರಥಾಂಕದ್ವಯಂ ಸಾ ಶಂಕಾಮಿತಿ ವಂಚಯನ್ ಗಿರಿಸುತಾಂ ಗಂಗಾಧರಃ ಪಾತು ವಃ. एतस्य श्लोकस्य पदच्छेदं वयं जानीमः. मौलौ किं नु महेश मानिनि जलं किं वक्त्रम् अम्बोरुहं किं नीलालकवेणी का मधुकरी किं भ्रूलता वीचिका किं नेत्रे शफरौ किमु स्तनयुगं प्रेंखत् रथांकद्वयं प्रेंखत् रथ अंकद्वयम् इति संधिविच्छेदः. साशंकाम् इति वञ्चयन् गिरिसुतां गंगाधरः पातु वः. सम्प्रति अर्थानुगुणम् एतस्य श्लोकस्य अन्वयं वयं पश्यामः. महेश मौलौ किं नु मानिनी जलं किं वक्त्रम् अम्बोरुहं किं नीलालकवेणी का मधुकरी किं भ्रूलता वीचिका किं नेत्रे शफरौ किमु स्तनयुगं प्रेंखद्रथांकद्वयम् इति साशंकां गिरिसुतां वञ्चयन् गंगाधरः वः पातु. एतस्मिन् श्लोके कविः सः गंगाधरः शिवः यः गंगां धरति सः अस्मान् पातु, अस्मान् सर्वान् रक्षतु, युष्मान् सर्वान् रक्षतु इति प्रार्थना कृता वर्तते. कीदृशः वर्तते सः? सः गिरिसुतां वञ्चयन् अस्ति. एवं तस्य लीला नाटकमस्ति. सः गिरिसुतां पार्वतीं वञ्चयन् वञ्चनां कुर्वन् अस्ति. लीला विनोदरूपेण, साक्षात् न वञ्चितवान्, लीला विनोदरूपेण सः वञ्चयन् अस्ति इति कविः प्रतिभया वदति. कीदृशी आसीत् सा गिरिसुता? साशंका आसीत्. तां साशंकां गिरिसुतां गंगाधरः वञ्चयन् आसीत्. सः सर्वान् पातु. कथं सा वञ्चिता अभवत् इत्युक्ते, यथा वयं सर्वे जानीमः, शिवः गंगां धरति, पार्वती न सहते, अन्या कापि स्त्री तत्र वर्तते इति, शिवस्य शिरसि वर्तते इति पार्वत्याः शंका वर्तते. शंकया सा कांश्चन प्रश्नान् पृच्छति शिवं. हे महेश, हे गौरीश, मौलौ किं नु विद्यते? मौलौ शिरसि शिखरे किमस्ति इति पृच्छति. तदा शिवः वदति, मानिनी सुन्दरी जलं तत् इति वदति. तत्र जलं विद्यते, तत्र कापि महिला नास्ति, तत्र जलं विद्यते इति. गौरी पुनः पृच्छति, वक्त्रं दृश्यते खलु, तत्र मुखं दृश्यते? नैव, तन्मुखं नैव, तत्तु अम्बोरुहं कमलं पद्मं दृश्यते इति शिवस्य उत्तरम्. पुनश्च तस्याः शंका वर्तते, किं नीलालकवेणी विद्यते खलु इति. तत्र
नीला वेणी कापि दृश्यते इति लम्बमाना वेणी दृश्यते खलु इति सा शङ्का पार्वती पृच्छति। तदा तस्याः शङ्कां निवारयन् शिवः वदति मधुकरी वर्तते भोः इति। मधुकरी मकरन्दं स्वीकर्तुं तत्र आगता वर्तते इति वदति। पुनश्च तत्र भ्रूलता दृश्यते भोः इति शिवं पृच्छति शिवा। तदा महेशः वदति सा वीचिका यथा तरङ्गः भवति तथा तत्र अस्ति, तरङ्गः वर्तते, तत्र कापि स्त्री नास्ति इति तस्य उत्तरम्। पुनश्च तस्याः शङ्का किं नेत्रे, तत्र नेत्रे दृश्येते खलु शिरसि। तदा शिवः वदति नैव, शफरौ भवतः तत्र, मीनौ तत्र भवतः, अतः तथा नेत्रे इव दृश्यते इति सः वदति। पुनश्च शङ्का अस्ति किं स्तनयुगं दृश्यते, वक्षोजौ दृश्यते खलु तत्र। तदा शिवः तस्याः शङ्कां निवारयन् वदति प्रेङ्खद्रथाङ्कद्वयम् इति। यथा नद्यां शिलाद्वयं भवति तथा तत्र दृश्यते, नद्याः तीरे तथा दृश्यते। तदा शिवः वदति तत्र नैव नैव स्तनयुगं नास्ति, तत्र प्रेङ्खद्रथाङ्कद्वयं भवति, इत्युक्ते जलराशिः एव अथवा शिलाद्वयं तथा दृश्यते इति तस्य उत्तरम्। एवं यदा पार्वती साशङ्का आसीत्, शङ्कायुक्ता आसीत्, तस्याः सन्देहं परिहर्तुं सा यदा प्रश्नम् अपृच्छत् तदा शिवः तस्याः शङ्कां निवारयितुम् एवं चमत्काररूपेण उत्तराणि सः दत्तवान्। सादृश्यत्वात् तथा सः चमत्काररूपेण एतादृशानि उत्तराणि सः दत्तवान्। एवं कविः स्वप्रतिभां प्रदर्शितवान् एतादृशानि पदानि संयोज्य। एवं तादृशः शिवः यः साशङ्कां गिरिसुतां वञ्चयन् आसीत् सम्भाषणद्वारा, लीलाविनोदसम्भाषणद्वारा, सः गङ्गाधरः, सः शिवः पातु अस्मान् सर्वान्, पातु युष्मान् सर्वान् सः पातु इति प्रार्थना। अयं श्लोकः शार्दूलविक्रीडितम् इति छन्दसि रचितः विद्यते। पुनरेकवारं गायाम। मौलौ किन्नु महेशमानिनिचलं, किं वक्त्रमम्बोरुहं, किं नीलालकवेणिका मधुकरी, किं भ्रूलता वीचिका, किं नेत्रे शफरौ, किमुस्तनयुगं प्रेङ्खद्रथाङ्कद्वयम्, सा शङ्कामिति वञ्चयन् गिरिसुतां गङ्गाधरः पातु वः। भवन्तः अपि एतादृशश्लोकानां कण्ठपाठं सङ्ग्रहं च कृत्वा अर्थं जानन्तु। अहं श्लोकाध्ययनम् इत्याख्यायाम् अस्यां मालिकायां 100 श्लोकानां विवरणं, तत्र कथं संस्कृतकवयः रमणीयम् अर्थं प्रतिपादितवन्तः इति दर्शितवान्, किञ्चित् पाठितवान् यथामति। अत्र केषुचित् श्लोकेषु पाठभेदाः स्युः। एषा मालिका ये संस्कृताध्ययनं कर्तुम् इच्छन्ति, ये आरम्भकर्तारः भवन्ति, संस्कृतानुरागिणः भवन्ति, तेषां कृते एषा मालिका निर्मिता वर्तते, न तु पण्डितं मन्यमानानाम् अथवा विदुषां कृते एषा मालिका निर्मिता नैव। यथामति मया बोधनं कृतं, मध्ये दोषाः त्रुटयः अवश्यं भवेयुः। यदि मया दोषाः कृताः ते सर्वे क्षन्तव्याः इति सम्प्रार्थ्य एनां मालिकां समापयामि। अनन्तानन्त धन्यवादाः। पुनः मिलाम।
ಸದಾಪಿ ಸಂಸ್ಕೃತೇನ ಸಂಭಾಷಣಂ ಕರ್ತುಂ ಪ್ರಯತ್ನಂ ಕುರ್ವಂತು, ಸಂಸ್ಕೃತ ಮಾತುಃ ಸೇವಾಂ ಕುರ್ವಂತು, ಅಸ್ಮಾಕಂ ಸಂಸ್ಕೃತೇಃ ರಕ್ಷಣಂ ಕುರ್ವಂತು. ಶುಭಮಸ್ತು. ವಂದೇ ಸಂಸ್ಕೃತ ಮಾತರಂ. ಜಯತು ಸಂಸ್ಕೃತಂ, ಜಯತು ಭಾರತಂ.